प्रियाः छात्राः, अभिनन्दनानि। अद्य वयं किरातार्जुनीयस्य प्रथमसर्गस्य तृतीयं, चतुर्थं च श्लोकं पठिष्यामः। आदौ प्रसङ्गं जानीमः। युधिष्ठिराय कटुवाक्यं न वक्तव्यम् इति विचिन्त्य सः किरातः स्वामिनः युधिष्ठिरस्य आज्ञां स्वीकृत्य वदति। इदानीं श्लोकस्य वाचनं शृणुमः। द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामधिगम्य भूभृतः ससौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। पदच्छेदः। द्विषां विघाताय विधातुम् इच्छतः रहसि अनुज्ञाम् अधिगम्य भूभृतः सः सौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थाम् इति वाचम् आददे इति। इदानीम् अस्य श्लोकस्य पदपरिचयं भावार्थं च पठामः। द्विषाम् इदं षकारान्तपुल्लिङ्गस्य द्विष् इति शब्दस्य षष्ठीविभक्तेः बहुवचनान्तं रूपम् अस्ति। शत्रूणाम् इति भावः। विघाताय इदम् अकारान्तपुल्लिङ्गस्य विघात इति शब्दस्य चतुर्थीविभक्तेः एकवचनान्तं रूपम् अस्ति। विनाशाय इति भावः। विधातुम् इदं तुमुन्नन्तम् अव्ययम्। अत्र वि इति उपसर्गः, धा इति धातुः, तुमुन् इति प्रत्ययः च अस्ति। विधातुम् अर्थात् कर्तुम्। इच्छतः इदं तकारान्तपुल्लिङ्गस्य इच्छत् इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तं रूपम् अस्ति। इच्छां कुर्वतः इति भावः। रहसि इदं सकारान्तनपुंसकलिङ्गस्य रहस् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं रूपम् अस्ति। एकान्ते इति भावः। अनुज्ञाम् इदम् आकारान्तस्त्रीलिङ्गस्य अनुज्ञा इति शब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम् अस्ति। आज्ञाम् इति भावः। अधिगम्य इदं ल्यवन्तम् अव्ययम्। अत्र अधि इति उपसर्गः, गम् इति धातुः, ल्यप् इति प्रत्ययः अस्ति। स्वीकृत्य इति भावः। भूभृतः इदं तकारान्तपुल्लिङ्गस्य भूभृत् इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तं रूपम् अस्ति। नृपस्य अर्थात् युधिष्ठिरस्य। सः इदं दकारान्तपुल्लिङ्गस्य तद् इति सर्वनामशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम् अस्ति। सः अर्थात् किरातः। सौष्ठवौदार्यविशेषशालिनीम् इदम् ईकारान्तस्त्रीलिङ्गस्य सौष्ठवौदार्यविशेषशालिनी इति शब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम् अस्ति। कोमलैः गभीरार्थवाचकैः शब्दैः च युक्ताम् इति भावः। विनिश्चितार्थाम् इदम् आकारान्तस्त्रीलिङ्गस्य विनिश्चितार्थ इति शब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम् अस्ति। विशेषतः निर्णीतार्थाम् इति भावः। इति इदम् अव्ययम्। वाचम् इदं चकारान्तस्त्रीलिङ्गस्य वाच् इति शब्दस्य द्वितीयाविभक्तेः
एकवचनान्तं रूपम् अस्ति वाणीम् इति भावः। आददे इदम् आङ् इति उपसर्गपूर्वकस्य उभयपदिनः डुदाय दाने इति धातोः कर्तरी लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति कथितवान् इति भावः। सन्धिः रहस्यनुज्ञाम् अस्य रहसि अनुज्ञाम् इति विच्छेदः। अत्र यण्सन्धिः अस्ति। समासः सौष्ठवौदार्यविशेषशालिनीम् अत्र सौष्ठवं च औदार्यं च विशेषः च इति सौष्ठवौदार्यविशेषाः इतरेतरद्वन्द्वसमासः अस्ति। पुनः सौष्ठवौदार्यविशेषैः शालते इति सौष्ठवौदार्यविशेषशालिनी तां सौष्ठवौदार्यविशेषशालिनीम् अत्र उपपदतत्पुरुषः समासः अस्ति। विनिश्चितार्थाम् अत्र विनिश्चितः अर्थः यस्यां सा विनिश्चितार्था तां विनिश्चितार्थाम् अत्र बहुव्रीहि समासः अस्ति। अन्वयः रहसि द्विषां विघाताय विधातुम् इच्छतः भूभृतः अनुज्ञाम् अधिगम्य सः सौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थां वाचम् आददे इति। इदानीम् अस्य श्लोकस्य भावावबोधनं पश्यामः। किरातः रहसि वाचम् आददे अर्थात् किरातः एकान्ते वाणीं निवेदितवान्। किरातः कीदृशीं वाणीम् एकान्ते निवेदितवान्? किरातः कोमलैः शब्दैः युक्तां वाणीम् एकान्ते निवेदितवान्। किरातः कस्य आज्ञां स्वीकृत्य कोमलैः शब्दैः युक्तां वाणीम् एकान्ते निवेदितवान्? किरातः स्वशत्रून् नाशयितुम् इच्छतः युधिष्ठिरस्य आज्ञां स्वीकृत्य कोमलैः शब्दैः युक्तां वाणीम् एकान्ते निवेदितवान्। अत्र भूभृतः इति कस्य कृते प्रयुक्तम्? अत्र भूभृतः इति युधिष्ठिरस्य कृते प्रयुक्तम्। अधुना अस्य श्लोकस्य भावार्थं जानीमः। वनेचरः शत्रूणां विनाशस्य इच्छायुक्तस्य युधिष्ठिरस्य अनुमतिं स्वीकरोति। पुनः सः एकान्ते विनयपूर्वकं सीमितैः प्रामाणिकैः कोमलैः च शब्दैः स्ववार्तां कथयति इति। अलङ्कारः अस्मिन् श्लोके परिकरः अलङ्कारः अस्ति। मित्राणि, अधुना अग्रिमं श्लोकं पठामः। प्रसङ्गः राजा युधिष्ठिरः किरातस्य अप्रियैः कठोरैः च वचनैः अप्रसन्नः भवेत् इति चिन्तयित्वा किरातः पूर्वम् एव क्षमायाचनं करोति। इदानीं श्लोकस्य वाचनं शृणुमः। क्रियासु युक्तैर्नृपचारचक्षुषो न वञ्चनीयाः प्रभवोऽनुजीविभिः अतोऽर्हसि क्षन्तुमसाधु साधु वा हितं मनोहारि च दुर्लभं वचः। पदच्छेदः क्रियासु युक्तैः नृप चारचक्षुषः न वञ्चनीयाः प्रभवः अनुजीविभिः अतः अर्हसि क्षन्तुम्
असाधु साधु वा हितं मनोहारी च दुर्लभं वचः इति। इदानीम् अस्य श्लोकस्य पदपरिचयं भावार्थं च पश्यामः। क्रियासु इदम् आकारान्तस्त्रीलिङ्गस्य क्रिया इति शब्दस्य सप्तमी विभक्तेः बहुवचनान्तं रूपम् अस्ति। उत्तरदायित्वेषु इति भावः। युक्तैः इदम् अकारान्तपुल्लिङ्गस्य युक्त इति शब्दस्य तृतीया विभक्तेः बहुवचनान्तं रूपम् अस्ति। नियोजितैः इति भावः। नृप इदम् अकारान्तपुल्लिङ्गस्य नृप इति शब्दस्य संबोधनस्य एकवचनान्तं रूपम् अस्ति। हे महाराज इति भावः। चारचक्षुषः इदं षकारान्तपुल्लिङ्गस्य चारचक्षुष इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम् अस्ति। दूतचक्षुषः इति भावः। न इदं निषेधार्थकम् अव्ययम्। नहि इति भावः। वञ्चनीयाः इदम् अकारान्तपुल्लिङ्गस्य वञ्चनीय इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम् अस्ति। वञ्चनं करणीयाः इति भावः। प्रभवः इदम् उकारान्तपुल्लिङ्गस्य प्रभु इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम् अस्ति। स्वामिनः इति भावः। अनुजीविभिः इदं नकारान्तपुल्लिङ्गस्य अनुजीविन् इति शब्दस्य तृतीया विभक्तेः बहुवचनान्तं रूपम् अस्ति। सेवकैः इति भावः। अतः इदम् अव्ययम्। अर्हसि इदं क्रियापदम्। इदं परस्मैपदिनः अर्हपूजायाम् इति धातोः कर्तरी लट्लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपम् अस्ति। योग्यः असि इति भावः। क्षन्तुम् इदं तुमुनन्तम् अव्ययम्। अत्र क्षम् इति धातुः तुमुन् इति प्रत्ययः अस्ति। क्षन्तुम् अर्थात् क्षमां कर्तुम् इति भावः। असाधु इदम् उकारान्तनपुंसकलिङ्गस्य असाधु इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् अस्ति। अप्रियम् इति भावः। साधु इदम् उकारान्तनपुंसकलिङ्गस्य साधु इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् अस्ति। प्रियम् इति भावः। वा इदम् अव्ययम्। हितम् इदम् अकारान्तनपुंसकलिङ्गस्य हित इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अस्ति। हितकरम् इति अर्थः। मनोहारी इदं नकारान्तनपुंसकलिङ्गस्य मनोहारिन् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अस्ति। रुचिकरम् इति भावः। च इदम् अव्ययम्। दुर्लभम् इदम् अकारान्तनपुंसकलिङ्गस्य दुर्लभ इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अस्ति। कठिनतया प्राप्यम् इति भावः। वचः इदं सकारान्तनपुंसकलिङ्गस्य वचस् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अस्ति। वचनम् इति भावः। सन्धिः। युक्तैर्नृप। अस्य युक्तैः नृप इति विच्छेदः अत्र विसर्गसन्धिः अस्ति। प्रभवो नुजीविभिः। अस्य प्रभवः अनुजीविभिः इति विच्छेदः अत्र
विसर्गसन्धिः पूर्वरूपसन्धिः च अस्ति। अतोऽर्हसि अस्य अतः अर्हसि इति विच्छेदः। अत्र विसर्गसन्धिः पूर्वरूपसन्धिः च अस्ति। समासः चारचक्षुषः। अत्र चाराः एव चक्षूंषि येषां ते इति चारचक्षुषः बहुव्रीहि समासः। असाधु। अत्र न साधु असाधु न तत्पुरुषः समासः। अन्वयः नृप क्रियासु युक्तैः अनुजीविभिः चारचक्षुषः प्रभवः न वञ्चनीयाः। अतः साधु असाधु वा क्षन्तुम् अर्हसि। यतः हितं मनोहारी च वचः दुर्लभम् इति। भावावबोधनम्। अत्र चारचक्षुषः इत्यस्य कः अर्थः अस्ति? अत्र चारचक्षुषः इत्यस्य दूतचक्षुषः इति अर्थः अस्ति। दूतचक्षुषः के भवन्ति? दूतचक्षुषः राजानः भवन्ति। राजानः किमर्थं दूतचक्षुषः इति कथ्यन्ते? राजानः दूतानां चक्षुःद्वारा एव सर्वं राज्यं पश्यन्ति, राज्यविषयकं ज्ञानं च प्राप्नुवन्ति। अतः ते दूतचक्षुषः इति कथ्यन्ते। स्वामिनः न वञ्चनीयाः। कीदृशाः स्वामिनः न वञ्चनीयाः? दूतचक्षुषः स्वामिनः न वञ्चनीयाः। कैः दूतचक्षुषः स्वामिनः न वञ्चनीयाः? उत्तरदायित्वेषु नियुक्तैः दूतैः दूतचक्षुषः स्वामिनः न वञ्चनीयाः। क्रियासु युक्तैः दूतैः दूतचक्षुषः स्वामिनः कथं न वञ्चनीयाः? क्रियासु युक्तैः दूतैः दूतचक्षुषः स्वामिनः मिथ्याभाषणेन न वञ्चनीयाः। क्षन्तुम् अर्हसि अर्थात् क्षमां करोतु। किरातः किमर्थं क्षमां याचते? किरातः अहं प्रियम् अप्रियं वा वचः वदेयम् इति विचिन्त्य क्षमां याचते। दुर्लभम् अस्ति। किं दुर्लभम् अस्ति? वचः दुर्लभम् अस्ति। कीदृशं वचः दुर्लभम् अस्ति? हितं मनोहारी च वचः दुर्लभम् अस्ति। छात्राः अधुना अस्य श्लोकस्य भावार्थं जानीमः। किरातः युधिष्ठिरं वदति, हे राजन्, उत्तरदायित्वेषु नियुक्तैः दूतैः राजानः मिथ्याभाषणेन न वञ्चनीयाः। तैः तत् एव वक्तव्यं यत् सत्यमस्ति। अतः अहं प्रियं वदेयम् अथवा अप्रियं वदेयं तत्र भवता अहं न दण्डनीयः, अपि तु क्षन्तव्यः। यतः हितकरं प्रियं च वचनं दुर्लभं भवति इति। सूक्तिः। अस्मिन् श्लोके हितं मनोहारी च दुर्लभं वचः इति सूक्तिः अस्ति। अस्य अर्थः मधुरं हितकारकं च वचनं दुर्लभं भवति इति। अलङ्कारः। अस्मिन् श्लोके काव्यलिङ्गः अर्थान्तरन्यासः च इति द्वयोः अलङ्कारयोः मिश्रणम् अस्ति। छात्राः, अस्मिन् भागे वयं किरातार्जुनीयस्य प्रथमसर्गस्य तृतीयं चतुर्थं च श्लोकं पठितवन्तः। अग्रिमे भागे पुनः मिलामः।
धन्यवादः।